आदिदेवा नमस्तुभ्यं प्रसीद मम भास्करा दिवाकरा नमस्तुभ्यं प्रभाकरा नमोऽस्तु ते सप्तास्वरदमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मतरं देवं तं सूर्यं प्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुण्यं च महासूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं बृहितं तेजपूज्यं च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं बन्दूकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं विश्वेशं विश्वकर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगतां नादं ज्ञानविज्ञानमोक्षदं महापापहरं दैवं तं सूर्यं प्रणमाम्यहं सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् आमिषं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवेद्रोगी जन्मकर्म दरिद्रता श्रीतैलमधुमांसानि एत्यजन्ति रवेद्दिने न व्याधिशोकदारिद्र्यं सूर्यलोकं च गच्छति इति श्रीशिवप्रोक्तं च श्रीसूर्याष्टकं सम्पूर्णम्।